राधा श्रीश्च यस्यास्ति वक्षसि वृन्दावनविहारन्तं श्रीकृष्णं हृदि चिन्तये। श्रीमच्छिक्षापत्री भाष्ये 84-100तमः श्लोकः। परिवेषणकर्त्री स्यात् यत्र स्त्री विप्रवेश्मनि न गम्यं तत्र भिक्षार्थं गन्तव्यमितरत्र तु। वर्णिनां धर्माचरणप्रकारम् अनुष्ठानप्रकारम् उपदिशन् वर्णिनः नैष्ठिकब्रह्मचारिणः ब्रह्मचर्यं प्रधानमिति कृत्वा तत्परिरक्षणम् अनिवार्यम्। तादृशात् तस्मात् ब्रह्मचर्यात् कदापि अयं नैष्ठिकः च्युतो न भवेत्। तदर्थं शास्त्रानुगुणं नियमादिकम् आरचय्य वर्णिनां कृते नैष्ठिकब्रह्मचारिणां कृते नियमोपदेशमेव करोति। तत्र भवद्भिः वर्णिभिः नैष्ठिकब्रह्मचारिभिः जाग्रतैर्भाव्यम्। भिक्षां विना तु वर्णिनः ब्रह्मचारिणः नित्य अशनव्यवस्थादिकं न भवितुमर्हति। अतः भिक्षार्थं गच्छेत् तदानीमपि नियमितरूपेण नियमपरिपालनं कर्तव्यं। तत्रापि स्त्रियादिविषये अनेन ब्रह्मचारिणा नैष्ठिकेन जाग्रतेन भाव्यम् इति तदत्र जाग्रत् वचनम् उपदिशति। भिक्षार्थं गच्छति, प्रसाद स्वीकारार्थं गच्छति, ब्रह्मचारिणाम् अधिकारः। नैष्ठिकत्वात् ब्रह्मचर्यलोपः यथा न भवेत् तथा तत्र भोजनादिकं कर्तव्यं। तत्र कदाचित् परिवेषणकर्त्री स्त्री स्यात् तदानीं तत्र न भोक्तव्यं स्पष्टयति। पाकादिकं यतोऽपि ब्राह्मणानां गृहं भवति चेत् तत्र गृहस्थस्य गृहं गत्वा एषः भोजनादिकं नैष्ठिकब्रह्मचारी उपादातुमर्हति। गच्छति तत्र परिवेषणार्थं स्त्री आगच्छति चेत् प्रतिनिवर्तनीयं। तत्र भिक्षा न ग्राह्या। यतोहि तत्रापि कदाचित् तदीय ब्रह्मचर्यलोप संभावना स्यात्। तदर्थम् अवकाशः एव न देयः। अतः नियमः आरचितः। यदि ब्रह्म परिवेषणकर्त्री तत्र विप्रवेश्मनि तदपि वदति। भोजनादि स्वीकारार्थं विप्रवेश्म गच्छति, तत्र परिवेषणकर्त्री स्त्री स्यात् चेत् तत्र भिक्षार्थं न गन्तव्यं। तत्परित्यज्य इतरत्र गन्तव्यम् इत्यर्थः। विप्रवेश्मनि स्त्री भवति चेत् तत्र भिक्षा न ग्राह्या। तद्भिन्नगृहमेव गन्तव्यं। कदाचित् क्षत्रियादयो भवन्ति चेदपि स्त्रीसम्बन्धो नास्ति भिक्षासमर्पणे, तदानीं तत्र उपादातुमर्हति अयम्। नाम ब्रह्मचर्यव्रतलोपः यथा न भवेत् तथा स्वां परिरक्ष्य सः भिक्षाग्रहणं कुर्यात्। तदत्र भाष्यकाराः अस्य श्लोकस्य व्याख्यानं कुर्वन्तः स्मृत्यादिषु उपपद्यमानं प्रमाणादिकमपि उद्धृत्य तदाधारेण विचार्य
अस्मत्कृते उत्तमं परामर्शं प्रयच्छन्ति एतस्मिन् विषये परिवेषणेति यत्र यस्मिन् विप्रस्य ब्राह्मणस्य वेश्म सद्मनिकेतनम् इत्यमरः वेश्म नाम सद्म गृहं निकेतनम् इत्यर्थः वेश्मनि गृहे इत्यर्थः वेश्म गृहं तस्मिन् स्त्री परिवेषणकर्त्री स्यात् स्त्री जातिः स्त्री इत्युक्तत्वात् सा वृद्धा वा भवेत् कन्या वा भवेत् कदाचित् अहं किं करोमि तत्र तु वृद्धा अस्ति माता अस्ति अतः गच्छामि कन्या अस्ति चेत् न इत्येवं रूपेण चिन्तयति चेत् न स्त्री सामान्यमेव न भवेत् तत्र परिवेषणविषये तथा अनेन पूर्णरूपेण अवलोक्य गन्तव्यम् अतः स्पष्टयति स्त्री जातिः कन्या तरुणी वृद्धा वा नारी तरुणी वा नारी वृद्धा वा नारी या कापि भवेत् परिवेषणं भोजनपात्रे भोजनीयपदार्थ अर्पणं तस्य कर्त्री परिवेषणकर्त्री परिवेषणं भोजनपात्रे भुज्यमानस्य अन्नस्य दानं या करोति सा परिवेषणकर्त्री परिवेषणकरणे कर्तृरूपेण विद्यमाना यदि कदाचित् स्त्री भवति तर्हि तत्र विप्रगृहे तादृशस्थलं भवति चेत् तत्र विप्रगृहं ब्राह्मणगृहमस्ति चेदपि तत्र भिक्षार्थं भोजनार्थं न गन्तव्यम् अत्र परिवेषणकर्त्री सा स्यात् चेत् भिक्षार्थं न गन्तव्यम् इति चेत् भिक्षा तु प्रार्थनारूपा खलु भवति भिक्षा इति तु अन्नं न भवति खलु भिक्षा इति विद्यमानत्वात् तत्र भिक्षाशब्देन भिक्षाकार्यस्य कृते यत् फलरूपं वर्तते अन्नं तदेव उच्यते तत् कथमुच्यते भिक्षा तस्य परिवेषणं भिक्षा अग्रे पूर्वमस्ति परिवेषणमिति भिक्षायाः परिवेषणं कथं भवति भिक्षा एव कार्या याञ्च तत्परिवेषणं कथं भिक्षाशब्दस्य भिक्षया प्राप्यमाणं यद्वर्तते तदेव उच्यते अन्नादिकम् अत एव परिवेषणम् इत्युक्तं भिक्षायाः परिवेषणमिति चेत् भिक्षायां प्राप्य भिक्षया प्राप्यमाणस्य अन्नस्य परिवेषणम् इत्यर्थः तादृशार्थः कथं लभ्यते इति चेत् तदुपपादयन्ति अत्र याञ्चा भिक्षार्थनार्दने इति अमरोक्तेः याञ्चा पर्यायेण भिक्षाशब्देन तत्प्राप्त अन्नं तेन तद्भोजनं लक्ष्यते याञ्चा भिक्षा नाम याञ्चा याञ्चा भोजनं भवति वा परिवेषणं भवति वा इति चेत् तत्र याञ्चा भिक्षार्थनार्दने इत्येवं रूपेण अन्नादनमस्ति खलु अन्नं तद्विषये एव तत्र भिक्षायाः अर्थः यो भवति भिक्षया यो अर्थो भवति प्राप्यमाणम् अन्नं तद्विषये एव उपलक्षणविधया उपपादनं वर्तते भिक्षाशब्दस्य अतः भिक्षा नाम भिक्षया प्राप्यमाणं भोजनं याञ्चया प्रार्थनया दानेन प्राप्यमाणं भोजनम् अन्नम् इति लक्ष्यते शक्यार्थमात्रस्वीकारे यदि केवलं भिक्षाशब्दस्य शक्त्यार्थः इति उच्यते तर्हि भिक्षा नाम याञ्चा तदानीं पूर्वं परिवेषणम् इत्यस्ति याञ्चायाः परिवेषणं भवति वा न भवति याञ्चया प्राप्यमाणस्य परिवेषणं भवति अहं गत्वा याञ्चां करोमि सः याञ्चा मया कृता इति कृत्वा अन्नं दातुम् उद्युक्ता भवति तदानीं याञ्चया प्राप्यमाणं यद्वस्तु वर्तते तदेव भिक्षा इत्युच्यते भिक्षाचर्यं कुरुष्व इत्येवं रूपेण कथनवेलायामपि भिक्षया अन्नसङ्ग्रहं कुरुष्व इत्येव अर्थः भिक्षारूपकार्येण प्राप्यमानं यद्वर्तते अन्नं तच्चर्यं कुरुष्व तद्विषयकचर्या प्रवृत्तिः
तदर्थम् एव एषः प्रार्थनां कुर्वन् भवति भिक्षां देहि इत्येवं रूपेण प्रार्थनां कुर्वन् गच्छेत्। प्रयोगः भवति इत्येव स्त्रीविषये एव, परन्तु सा आगत्य भिक्षां ददाति चेत् नैष्ठिकब्रह्मचारी न स्वीकुर्यात्, स्वीकर्तुं प्रवृत्तः न भवेत्। प्रवृत्तो भवति चेत् कदाचित् तस्य ब्रह्मचर्यपरिरक्षणे क्लेशः समुत्पन्नः भवेत्, क्लेशसम्भावना वर्तते, अतः तन्निवारणीयः। अतः ब्रह्मचर्यपरिरक्षणार्थं सम्भावनाभूमिनिवारणमपि कुर्वन्ति। तत् क्रियते चेदेव ब्रह्मचर्यं परिरक्षितं भवति। यतेः एवञ्च नैष्ठिकब्रह्मचारी तयोर्विषये अयं नियमः। तत्रापि यतिविषये नास्ति चेदपि ब्रह्मचारिविषये तु अस्ति एव, नाम नैष्ठिकब्रह्मचारिविषये, यतोहि तत्कृते सम्भावनाभूमिः अधिका। गृहस्थाश्रमं पूर्णरूपेण प्राप्य वानप्रस्थद्वारा योऽयं सन्न्यासमुपाहितवान् तत्कृते न भवेत् कदाचित्, सा सम्भावनाभूमिः न भवेत्। नाम ब्रह्मचर्यस्य कृते क्लेशकारणं न भवेत्। परन्तु योऽयं नैष्ठिकब्रह्मचारी तत्कृते पतनभीतिसम्भावना वर्तते, अतः तन्निवारणीयम् इत्येवं रूपेण उच्यते। नाम कोऽर्थः? स्त्रीप्रसङ्गः एव सर्वथा दूरीकार्यः, दूरोत्सारणीयः, अतः अयं नियमं स्पष्टयति, इमं नियमम् उपादाय स्पष्टयति। अतः अत्र परिवेषणादिपदवैयर्थ्यापत्तेः शक्यार्थमात्रस्वीकारे यदि भिक्षा नाम याञ्चा इति स्वीक्रियते, तत्र परिवेषणं कस्य भवति? भिक्षापरिवेषणं खलु, भिक्षया प्राप्तस्य, याञ्चया प्राप्तस्य इत्यर्थः, अन्नम् इत्यर्थः। अतः भिक्षया प्राप्तमेव अन्नं भिक्षाशब्देन उच्यते इत्यर्थः। तत् कथमुच्यते चेत् तत्रापि अनेकार्थकोशं पश्यन्तु। भिक्षा इत्यस्य याञ्चा इत्यर्थोऽपि अस्ति। भिक्षया प्राप्यमाणं यदन्नादिकं वर्तते फलरूपं, तदपि भिक्षाशब्देन उच्यते। कोशोक्तं वाक्यमेव उद्धृत्य दर्शयति। यद्वा भिक्षा सेवा प्रार्थनयोर्भृतौ भिक्षितवस्तुनि, भिक्षा सेवा प्रार्थनयोः भृतौ, सेवायाः भृतिः प्रार्थना तत्रापि अस्ति। एवं भिक्षितवस्तूनि अपि भिक्षाशब्दः। भिक्षितं किं वस्तु, भिक्षया प्राप्तं तदेव भिक्षितम्, अन्नादिकं, तत्रापि भिक्षाशब्दः। अतएव उच्यते मया तु भिक्षा एव भुज्यते, मत्कृते अन्यत् किमपि पाकादिकं न कर्यामि। भिक्षा भुज्यते चेत् भिक्षा तु याञ्चा क्रिया भुज्यते वा? न, भिक्षाशब्दस्य भिक्षया प्राप्तं यत् भिक्षितं वस्तु अस्ति तदपि वाचकं, तस्यापि वाचकः अयं शब्दः भिक्षाशब्दः। अतः भिक्षितवस्तूनि अपि भिक्षाशब्दप्रयोगः वर्तते इति अनेकार्थसङ्ग्रहोक्तेः अनेकार्थसङ्ग्रहे अनेकार्थकोशे स्पष्टरूपेण सङ्गृह्य उपपादनात् भिक्ष्यते इति भिक्षा इति कर्मणि व्युत्पत्तिः। भिक्ष्यते इति भिक्षा, किं भिक्ष्यते? अन्नम्। अतः अन्नमेव भिक्षाशब्देन उच्यते इति कर्मणि घञ् प्रत्यये साक्षात् सम्बन्धः एव। नाम भिक्षा अन्ने एव, भिक्षया प्राप्यमाण अन्ने एव भिक्षाशब्दप्रयोगः भवति। कर्मणि घञ् प्रत्यये प्रोक्ते कर्मणि व्युत्पत्त्या इत्यर्थः।
गम्यं न गन्तव्यं न गम्यं न गन्तव्यं परिवेषणकर्त्री स्त्री स्यात् चेत् न गन्तव्यं न गम्यं तद्दर्शनात् किमर्थं न गन्तव्यं इति चेत् तद्दर्शनात् नाम स्त्रीदर्शनात् ब्रह्मचर्य व्रतभङ्ग आपत्तिः व्रतभङ्गः भवत्येव इति न केचन ब्रह्मचारिणः नैष्ठिकाः अपि भवेयुः तेषां कृते तादृशपतनभीतिः न स्यात् साक्षात् भगवति रममाणानां कृते साक्षात् या कापि स्त्री अप्सरस्त्री समायाति चेदपि तत्कृते भङ्गो न भवति परन्तु अयं सामान्यनियमो न भवितुमर्हति सर्वेषां समानरूपेण वर्णिनां नाम नैष्ठिकब्रह्मचारिणां सर्वेषां कृते अयं नियमो भवितुं नार्हति बहुभागः नैष्ठिकब्रह्मचारिणां कृते ब्रह्मचर्यपरिरक्षणे महान् प्रयासः प्राणवियोगकालपर्यन्तमपि महान् प्रयासः पर्यन्तकालावधि अपि महान् प्रयासः कार्यो भवति कदा पतितो भवति इति वक्तुमेव न शक्नोति क्रियया वा कर्मणा वा दर्शनादिना वा न भवेत् मानसिकवृत्त्यापि पतितो भवितुमर्हति प्रज्ञापराधादिषु अवकाशः भवेत् तादृश अवसरः अपि न भवेत् चेत् एतादृशः प्रसङ्गः सामान्यनियमदृष्ट्या तु निवारणीयः ये केचन तादृशाः नैष्ठिकाः भगवति रताः तत्तादृशानां कृते व्रतभङ्गस्य अवसरः अपि नास्ति चेत् तत्तादृशानां कृते अयं न नियमः परन्तु सामान्यनियमः अयं सामान्यनियमरूपेण विद्यमानत्वात् तैरपि परिपालनीयमेव अन्यथा मद्गुरुणा एवं कृतम् अतः मयापि नैष्ठिकब्रह्मचारिणा एवं कर्तुं शक्यते इति सः चिन्तयेत् अतः न्यूनान्यूनं शिष्यशिक्षार्थं वा तेनापि तादृशं नियमादिकं गुरुणा अपि नाम नैष्ठिकब्रह्मचारिरूपेण विद्यमान परम्परायां योऽयं गुरुस्थाने भवति ज्येष्ठो भवति प्रेष्ठो भवति वृद्धो भवति तादृशेनापि अयं नियमः नियमेन परिपालनीयः अतः महाराजः साक्षात् तादृशप्रसङ्गः सर्वथा निवारणीयः इति दृष्ट्या एव स्त्रीप्रसङ्गः भिक्षायां सम्भवति चेदपि न ग्राह्यं प्रतिनिवृत्तः भवेत् अन्यः मार्गः शोधनीयः तस्मात् न प्राप्तव्यं यत्र स्त्रियादिसम्बन्धो नास्ति तत्र गत्वा भिक्षाचर्यं कर्तव्यं स्पष्टम् अतः स्पष्टयति पश्यन्तु अत्र न गम्यं न गन्तव्यं तद्दर्शनात् स्वस्य ब्रह्मचर्यव्रतभङ्गापत्तेः न गन्तव्यं तत्र तद्वेश्म वेश्म इति चेत् गृहं विप्रवेश्मनि विप्रस्य ब्राह्मणस्य वेश्म गृहं यदा तदपि न गन्तव्यं तद्वेश्मेति कर्मार्थतो ज्ञेयं तद्वेश्म तदीयं वेश्म इत्यर्थः इतरत्र तु इतरत्र तु गन्तव्यम् इतरत्र तु इति तथा वदति गन्तव्यम् इतरत्र तु यत्र पुरुषः परिवेषणकर्ता भवेत् तत्र तु इतरत्र तु यत्र पुरुषः अस्ति तत्र तु गन्तव्यं गत्वा तत्र भोजनं कर्तव्यम् इत्यर्थः यत्र पुरुषः एव परिवेषणार्थं भवति तत्र भोजनमपि कर्तव्यम् अत्र विप्रवेश्मग्रहणं भिक्षाचरणे तत्प्राधान्यद्योतनार्थं पक्वान्नभिक्षार्थञ्च इति ज्ञेयम् विप्रवेश्मग्रहणम् इति उक्तं खलु तत्किमर्थं भिक्षाचरणे तस्य प्राधान्यं भिक्षाचरणे अत्यन्तम् उत्कृष्टगृहे एव भिक्षाग्राह्या सो समाजे उत्कृष्टः इति चेत् एषः ब्राह्मणः किमर्थमिति चेत् ब्रह्मणः परमपुरुषस्य
उपासने निरतः यत् सार्वकालिकरूपेण तदेव आराधनादिकं करोति, तदेव कृत्यादिकं करोति, तदेव अनुष्ठानादिकं करोति, सदैव भगवती भवति इति कृत्वा तद्वेश्म श्रेष्ठं पवित्रम् इति कृत्वा प्राधान्यदृष्ट्या उक्तम्। किञ्च पक्वान्नभिक्षार्थं भिक्षादृष्ट्या पश्यामः चेदपि ब्राह्मणस्य गृहं श्रेष्ठम्। तत्र परम्परया एव पवित्रतायाः शुद्धेः अपि स्थिरत्वात् अतः तत् प्राधान्येन उक्तं। तर्हि क्षत्रियगृहं वैश्यगृहं भिक्षार्थं न गन्तव्यं वा इति गन्तुं शक्यते। आमान्नं गृह्यते, तत्र अपक्वान्नं गृहीतव्यं चेत् यत्र क्वापि गन्तुं शक्यते, स्वीकर्तुं शक्नोति। तत्रापि पक्वान्नं ग्राह्यं चेत् पवित्रता रक्षणीया, तद्यत्र अस्ति तत्र स्वीकर्तव्यं। यदि एषः वैश्यः तर्हि क्षत्रियगृहमपि गत्वा पाकान्नं पक्वान्नं स्वीकर्तुं शक्नोति। सामान्यनियमः ब्राह्मणः भवति चेत् सः क्षत्रियगृहे वा वैश्यगृहे वा भिक्षां न स्वीकुर्यात्, आमान्नभिक्षां स्वीकर्तुं शक्नोति। आमं नाम अपक्वं शाखरूपेण विद्यमानं धनधान्यादिरूपेण विद्यमानं स्वीकर्तुं शक्नोति। साधुः भवति चेत् तदानीमपि अयं नियमः, यतोहि सः परस्य गृहे पक्तं किमपि न भुङ्क्ते, स्वयं पाकी, अतः तदानीं सः कर्तुं शक्नोति स्वकीयं। यत्र यतिः भवति परमहंसः, ब्रह्मचारी भवति, तयोः कृते तु पूर्णरूपेण भिक्षा एव प्रोक्ता, पक्वान्नस्वीकारः एव प्रोक्तः। पक्वान्नस्वीकारः उत्तमगृहेषु गत्वा अनेन स्वीकर्तव्यं। तर्हि ब्रह्मचारी वैश्यगृहे क्षत्रियगृहे पक्वान्नस्वीकारार्थम् अर्हो भवति वा न वा चेत्, यदि ब्राह्मणगृहं न लभ्यते तर्हि क्षत्रियगृहम् अथवा वैश्यगृहं वा गच्छेत्। यतोहि तत्कृते पाके अधिकारो नास्ति, पाकं कर्तुं न शक्नोति ब्रह्मचारी यतिः अपि। अतः सः पक्वान्नग्रहणार्थं क्रमेण ब्राह्मण अभावे क्षत्रियः, क्षत्रिय अभावे वैश्यः इत्येवं रूपेण तत्र गत्वा अन्नं स्वीकर्तुं शक्नोति। तत्रापि ते योग्याः उत अयोग्याः इत्येतस्मिन् विषये विवेचनं कृत्वा गच्छति। तत्तु ब्राह्मणगृहविषये अस्ति। तदीयम् ऐश्वर्यादिकं योग्यमार्गे समागत्य तद्वारा सः दानादिकं करोति, आहोस्वित् अन्यायमार्गेण सम्पादितं, सः किं योग्यः उत अयोग्यः, तस्मिन् तादृशः भावः अस्ति उत न इत्यादिकं सर्वं विविच्य तदाधारेण निर्णीय तत्तादृशं गृहादिकं गन्तुमर्हति। तत्सर्वं प्रमाणपुरस्सरम् उपपादयन्ति अत्र भाष्ये स्पष्टमिति पश्यन्तु। भिक्षाचरणे तत्प्राधान्यद्योतनार्थं नाम ब्राह्मणप्राधान्यद्योतनार्थं पक्वान्नभिक्षार्थञ्च विप्रवेश्मनि इत्येवं रूपेण प्रोक्तम्। यतिश्च ब्रह्मचारी च पक्वान्नस्वामिनौ उभौ, यतिः एवञ्च ब्रह्मचारी, परमहंसः एवञ्च ब्रह्मचारी इति अनयोः द्वयोः अधिकारः पक्वान्ने एव, आमान्ने नास्ति। आमान्नं स्वीकर्तुं एते अर्हाः एव न। अतः एताभ्यां पक्वान्नभोजनार्थमेव गन्तव्यं, ब्राह्मणगृहमेव गन्तव्यं, नाम श्रेष्ठगृहमेव गन्तव्यं। ब्राह्मण अभावे क्षत्रियः, क्षत्रिय अभावे वैश्यः। तत्र याज्ञवल्क्यश्च आह ब्राह्मणेषु चरेद्भैक्ष्यम् अनिन्द्येष्वात्मवृत्तये। अनिन्द्येषु ब्राह्मणेषु गृहेषु, ब्राह्मणस्य गृहे अनिन्द्यब्राह्मणगृहे, निन्द्यब्राह्मणगृहे न, नाम तुच्छं कार्यं करोति,
स्व आश्रमोचितं कार्यं न करोति, नित्यनैमित्तिकादि प्रायश्चित्तादिकं न करोति, नित्ययज्ञादिकं न करोति, ब्राह्मण नाम्ना वर्तते ब्राह्मणो न तत्तादृशः निन्द्यः, निन्द्यगृहे निन्द्यब्राह्मणगृहे तु अनेन भोगादिकं भोजनादिकं न कर्तव्यम्, अपि तु चरेत्। कुत्र? आत्मशुद्धया, आत्मवृत्तिः भवेत् खलु, स्वस्य वृत्तिः नित्यवृत्तिः चरेत् खलु, तदर्थम् इमौ नाम यतिब्रह्मचारिणौ ब्राह्मणस्य गृहं गत्वा चरेत्, भैक्ष्यं चरेत्। अनिन्द्यब्राह्मणेषु अनिन्द्येषु इति किमर्थं प्रोक्तम्? अभिशस्ताः न भवेयुः, शापिताः अभिशस्ताः इति चेत् पतिताः, धर्मात् पतिताः, नित्यनैमित्तिकादिकं न आचरन्ते, तर्हि तत्र न गन्तव्यं। नित्ययज्ञादिकं वैश्वदेवादिकं वा न करोति चेत् तादृशस्य ब्राह्मणस्य कृते जलमपि न पातव्यं, भोजनं किम्? अतः पतितब्राह्मण बिडालवृत्ति बकवृत्त्यादिव्यतिरिक्तेषु इति वदति। बिडालवृत्तिः चेत् चौर्यं कृत्वा सम्पादितं चेत् तादृशस्य गृहे न। बकवृत्तिः चेत् अन्यं कमपि मारयित्वा नाशयित्वा सम्पादितं भवति चेत् तदपि न। अतः बकवृत्त्यादिः व्यतिरिक्तेषु स्वधर्मनिरतेषु भैक्ष्यं चरेत्। स्वस्य धर्मः यो वर्तते वर्णोचितः आश्रमोचितः तस्य गृहात् एव कर्तव्यं भैक्ष्यं चरेत् इति अनिन्द्येषु इत्याकारकशब्दस्य कृते याज्ञवल्क्यस्मृतौ मिताक्षरटीकायां व्याख्यानं करोति। इति मिताक्षरा अनिन्द्येषु इति चेत् पतितादिभिन्नेषु अभिशस्तादिभिन्नेषु ब्राह्मणगृहेषु बिडालवृत्ति भकवृत्त्यादि रहितेषु ब्राह्मणगृहेषु इत्यर्थः। कुतः एवं प्रोक्तम्? आहारं शुद्धं भवेत् खलु, अतः तत्र अभिशस्तगृहे प्राप्तम् अन्नम् अभिशस्तमेव खलु भवति, दूषितमेव भवति। चौर्येण सम्पादितात् गृहात् अन्नदानं भवति चेत् तदन्नं भुज्यते चेत् तद् अन्नम् एव दोषदूषितं। दोषदूषितं येनं शुद्धं न करोति, अपि तु इतोप्यतिशायितरीत्या दुष्टमेव करोति येनं। नाम शुद्धमन्नम् अस्ति चेदेव सत्त्वगुणप्रवृद्धिः भवति। यतोहि यावत्पर्यन्तं मयि सत्त्वविलासः न भवति, रजस्तमसोः एव आधिक्यं, तदानीम् अहम् अपराधे भवामि, आहोस्वित् तमसि अज्ञाने भवामि। मम सत्त्वगुणवृद्धिः भवेत्। सत्त्वगुणवृद्धिः कदा भवति? आहारं शुद्धं चेत्। अशुद्धात् स्थानात् उपात्तेन आहारेण सत्त्वगुणवृद्धिः न भवति, प्रत्युत तद्व्यतिरिक्तं रजोवृद्धिः आहोस्वित्, ततोपि क्षुल्लकं तमोवृद्धिरूपं वा भवति। अतः अनिन्द्यं तद्गृहात् भिक्षादिकम् उपादेयं, निन्द्यात् गृहात् दूषितात् गृहात् न उपात्तव्यम्। अतः स्पष्टयन्ति किमर्थम् इति। आहारशुद्धौ सत्त्वशुद्धिः, सत्त्वशुद्धौ ध्रुवा स्मृतिः, स्मृतिलम्भे सर्वग्रन्थीनां विप्रमोक्षः। मोक्षः अपेक्षितः। मोक्षः कदा भवति? ग्रन्थिच्छेदो भवति चेत्। ग्रन्थिः शरीरे एव सर्वत्रापि अस्माकं कृते एव प्रकृतिसम्बन्धेन विद्यमाना ग्रन्थिः। पत्नीपुत्रादिविषये ग्रन्थिः, शरीरविषये ग्रन्थिः, शरीरसम्बन्धी भोगविलासे ग्रन्थिः। एतत् सर्वम् अपगच्छेत्। तत् कदा भवति? रजस्तमसोः न्यूने सति, सत्त्वस्य प्रवृद्धौ सति। सत्त्वप्रवृद्धिः एव न भवति चेत् कथम्? सत्त्वप्रवृद्धिः कदा भवति? आहारशुद्धौ सत्त्वशुद्धिः। सत्त्वशुद्धिरस्ति चेदेव निश्चलं ध्यानं।
तदानीमेव स्मृतिः, निश्चला स्मृतिः। सत्त्वशुद्धौ ध्रुवा स्मृतिः इत्युक्तम्। अप्रकंपा स्मृति। अभी सुबह में थोड़ा ध्यान होगा, 2 मिनट के बाद वो चला जाता है। प्रकंपित कंपित स्मृति, अकंपितम स्थिरम एकाग्रम आत्मविश्वासेन पूर्ण रूपेण विद्यमानं तद्ध्यानं तो तदानीमेव संभवति यदा सत्व प्रवृद्धि, तन्नास्ति चेत् न भवति। अतः स्पष्टयति यत् सत्त्वशुद्धौ ध्रुवा स्मृतिः, स्मृतिलम्भे सर्वग्रन्थीनां विप्रमोक्षः, तस्य तु मूलम् आहारम्, आहारं शुद्धमेव भवेत्। अतः शुद्धात् आश्रयस्थानात् उपाहितं भवेत्। अतः प्रोक्तम् एवं रूपेण ब्राह्मणेषु चरेद्भैक्ष्यं यद् अनिन्द्यम् आत्मवृत्तये इत्येवं रूपेण। अतः मोक्षधर्मेषु च उक्तं, मोक्षधर्मे अपि प्रोक्तं श्रीमन्महाभारते। किमिति प्रोक्तं? विधिज्ञेभ्यो द्विजातिभ्यो ग्राह्यम् अन्नं विशिष्यते। विधिज्ञेभ्यो विजातिभ्यो ग्राह्यम् अन्नं, द्विजातिभ्यो ग्राह्यम् अन्नं विशिष्यते। द्विजातिः, द्विजानां गृहं, तद्गृहात् द्विजातिः, तस्मात् प्राप्तम् अन्नं विशिष्यते। केते द्विजाते? विधिज्ञः, विधिं जानाति इति विधिज्ञः। सत्सम्प्रदाये विद्यमानं यत् सन्ध्योपासनादिकं यज्ञयागादिकं निखिलं विद्यादिकं जानन्ति, तादृशस्य विद्वत्पुरुषस्य ब्राह्मणस्य गृहात् अन्नं विशिष्यते। कुतः? आहारनियमेनास्य पाप्मा शाम्यति राजसः। आहारनियमेन पाप्मा राजसः अपि नष्टो भवति। वैमनस्यञ्च विषये यान्त्यस्य करणानि च, अस्य करणानि अपि विषयवैमनस्यं प्राप्नुवन्ति, विषयविमुखतां। विषये मनः समनः भवति, विषये मनः न भवति तर्हि विमनसः भवति इन्द्रियाणि। विषये वैमनस्यम् इन्द्रियाणि करणानि यान्ति, अस्य करणानि यान्ति। कस्य? यस्य आहारनियमो वर्तते तस्य। कभी कभी बोलते हैं ना, इन्होंने क्या खाया होगा, इसका सोच ऐसा है। क्या तो सोच भी खाने का आधार से होता है, खाने का तत्व। इसलिए खाने का तत्व राजस नहीं होनी चाहिए, तामस तो सर्वथा नहीं, सत्वपूर्णं भवेत्। अतः सत्वपूर्णं सत्वगुणवर्धकरूपेण विद्यमानम् इदम् एतादृशम् इत्येवं रूपेण नियमितं पट्टिकारूपेण आरचय्य अस्मत्कृते ऋषिभिः अनुगृहीतं वर्तते। अतः लशुनादिकं मास्तु, मांसादिकं मास्तु, अन्यसम्बन्धादिकं मास्तु, वर्जितं मास्तु, गतरसं मास्तु, पूतिः मास्तु, पर्युषितम् अन्नं मास्तु। तत्र सर्वत्रापि गुणवृद्धिः रजस्तमसोः एव भवति, सत्त्वस्यैव भवेत्। शुद्धस्य तदानीं पक्वरूपेण स्वीकृतस्य धान्यादिना उपात्तस्य, सात्विकधान्यादिना उपात्तस्य, भगवते निवेदितस्य, दोषरहितस्य, परमपवित्रस्य अन्नस्य भोगः सत्वोद्रेकाय कल्पते। अतः आहारनियमः अपेक्षितः। अन्यथा यत्र क्वापि यदा कदापि यत्किमपि उपलभ्यते चेदपि स्वीकर्तुं शक्यते, परन्तु सः सामान्यः नियमः नास्ति। आपत्कालः अस्ति चेत् तदानीं भवति। अस्माभिरेव आपत्कालः समुत्पादनीयः न। अहं तत्र गतवान्, किं करोमि, भुक्तवान्, यतोहि आपत्कालः।
गमनात् पूर्वमेव समायोज्य गच्छतु नाम तन्न क्रियते तत्र गत्वा आपत्कालः इत्युच्यते तर्हि आपत्कालोऽपि अनेनैव उपकल्पितः खलु तदानीं तु दोषः भवत्येव उपवासः वरं तदानीं स्पष्टयति वा मोक्षद विधिज्ञेभ्यः आहारनियमेनास्य आत्मासांशाम्यति राजसः वैमनस्यञ्च विषये यान्त्यस्य करणानि च श्रीमद्भागवते च उक्तं वानप्रस्थाश्रमपदेषु अभीक्ष्णं भैक्षमाचरेत् संसिद्ध्याशु असम्मोहः शुद्धसत्त्वशिलान्धसा वानप्रस्थ आश्रमपदेषु वानप्रस्थो भवति चेत् एवञ्च सन्यासी भवति चेदपि सः नित्यं भैक्षमाचरेत् अभीक्ष्णं भैक्षं निश्चयरूपेण दोषरहितं तादृशं भैक्षमाचरेत् किमर्थम् इति चेत् आशु शुद्धसत्त्वः संसिद्ध्यति शीघ्रं शुद्धसत्त्वः सः शुद्धसत्त्वपरिपूर्णो भवति अतः पवित्रम् अन्नमेव तेन भिक्षाचर्यरूपेण ग्राह्यम् आपत्काले तु आहमेधातिथि आपत्कालो भवति चेत् भवितुमर्हति ब्राह्मणक्षत्रियविषां मेध्यान्न भैक्षमाचरेत् आद्यस्यासम्भवे तत्र ह्यादात् तत्र हि आददीतोत्तरोत्तरा कियत् स्पष्टं पश्यतु आपत्काले ब्राह्मणक्षत्रियविषां ब्राह्मणगृहे क्षत्रियगृहे वैश्यगृहे अपि स्वीकर्तुं शक्नोति नाम कदाचित् निन्द्यः ब्राह्मणो भवति चेदपि स्वीकर्तुं शक्नोति वैश्यक्षत्रियगृहे अपि स्वीकर्तुं शक्नोति परन्तु तत्रापि पूर्वापरं चिन्तनीयं तत् स्पष्टयन्ति आद्यस्य असम्भवे द्वितीयः द्वितीयस्य असम्भवे तृतीयः आद्यः ब्राह्मणः तद्गृहे न भवति चेत् क्षत्रियगृहं क्षत्रियगृहे न भवति चेत् वैश्यगृहम् इत्येवं रूपेण इत्यर्थः उत्तरोत्तरा तदाधारेण उक्तं चातुर्वर्ण्यं चरेत् भैक्ष्यम् अन्यथा चतुर्वर्णेषु अपि भैक्ष्यं स्वीकर्तुं शक्नोति यदि कृत्वा यत्र क्वापि पटेल् गृहं वा गत्वा ततोपि अधस्तरम् अन्यत्र वा गत्वा भैक्षादिकं स्वीकर्तुं शक्नोति सः पटेलः उत्तमः चेत् सत्सङ्गी चेत् योग्यः चेत् सन्मार्गे वर्तते चेत् तदापि ब्राह्मण अभावे स्वीकर्तुं शक्नोति आपत्कालः चेत् स्वयमपि कर्तुं न शक्नोति चेत् अन्यथा आमभिक्षा एव न अतः चातुर्वर्ण्यं चरेत् भैक्ष्यम् इति च मिताक्षरायाम् आपत्कालनिर्वाहिका स्मृतिः मिताक्षरायाम् आपत्काले एवं रूपेण कर्तुं शक्यते इति आपत्कालनिर्वहणार्थमपि स्मृतिवचनमस्मत्कृते उपलभ्यते अतः प्रमाणं स्पष्टरूपेण स्मृतिकाराः अस्मत्कृते अयच्छन् तन्मार्गेणैव गत्वा अस्माभिः भिक्षाचर्यादिकमपि कर्तव्यम् अतः तदाधारेणैव भिक्षान्नग्रहणादिकमपि भवेत् अतः नैष्ठिकब्रह्मचारी स्त्रीसम्बन्धेन कदाचित् भिक्षा भवति चेत् तस्मात् न गृह्णीयात् इति स्पष्टयन्ति तत्र आमान्नभिक्षा सर्वत्र कार्या चातुर्वर्ण्यं चरेत् भैक्ष्यम् इत्यस्ति चातुर्वर्ण्यं चरेत् भैक्ष्यं नाम आमान्नभैक्ष्यं तत्र तु नियमो नास्ति क्लेशो न भवति अतः पक्वान्नभिक्षाविषये एव ब्राह्मणक्षत्रियविषां मेध्यान्नम् आददीत उत्तरोत्तरा इत्येवं रूपेण प्रोक्तम् परन्तु आमान्नभिक्षा भवति चेत् तत्तु सर्वत्र कार्या पक्वान्नभिक्षा तु स्वधर्मस्थ ब्राह्मणगृहेष्वेव इति व्यवस्था स्वधर्मस्थ नाम स्वधर्मस्थगृहेषु कर्तुं शक्यते एवञ्च ब्राह्मणगृहे अपि कर्तुं शक्यते
क्षत्रियः भवति चेत् नैष्ठिकब्रह्मचारी सः स्वधर्मे विद्यमानगृहेषु भिक्षां स्वीकर्तुं शक्नोति तत्रापि नियमादिकं सर्वं परिपाल्यते चेत् अन्यथा तु न एवं ब्राह्मणगृहे स्वीकर्तुं शक्यते तत्रापि नियमादिकं भवेत् तदानीमेव ब्राह्मणः स्ववर्णधर्मादि नियमेन वर्तते चेत् तत्र स्वीकर्तुं शक्नोति इत्यर्थः इति अन्ततो गत्वा शुद्ध्यशुद्ध्यादिकं पवित्र अपावित्र्यादिकं सर्वं सम्यक् आलोक्य विचार्य योग्यमन्नं सत्त्वगुणवर्धकम् अन्नादिकमेव स्वीकार्यम् इति तात्पर्यम् क्षत्रवैश्यजातीनां ब्रह्मचारिणां तु स्वधर्मस्थस्वजातीयगृहे तदेव स्पष्टयन्ति क्षत्रियजाती वैश्यजातिः भवति चेत् ब्रह्मचारी तदानीं स्वधर्मस्थस्वजातीयगृहे एवं स्वोत्तमजातीयगृहे वैश्यजातीयो भवति चेत् क्षत्रियगृहे एवञ्च ब्राह्मणगृहे अपि स्वीकर्तुं शक्नोति पक्वान्नभिक्षां स्वोत्तमजातीयगृहे च पक्वान्नभिक्षाचरणम् अपि अदुष्टम् इति अन्यत्र विस्तरः एतस्मिन् विषये स्पष्टरूपेण अन्यत्र भाष्यादिषु उपपादितत्वात् विस्तृतरूपेण ग्राह्यम् इतोप्यधिकम् अपेक्षितं चेत् एतत् सर्वम् अन्यत्र विस्तररूपेण अवलोकनीयम् नाम धर्मशास्त्रादिग्रन्थेषु इत्यर्थः भिक्षा च रसलौल्यादिना एकस्यैव गृहे बहुवारं न कार्यः भिक्षा क्रियते तेषां गृहे भिक्षा सम्यक् भवति इति कृत्वा तद्गृहे एव वारं वारं गत्वा भिक्षादिकं न स्वीकर्तव्यम् तत् एकं रसलोलुपता एतस्मिन् भवति रसलोलुपता वर्जनीया यतोहि नैष्ठिकब्रह्मचारी एवं द्वितीयम् एकस्य गृहे एव भिक्षार्थं गम्यते तर्हि तत्कृते क्लेशो भवति प्रत्यहं बहूनां कृते भिक्षा प्रदानम् इत्येवं रूपेण भवति चेत् तदानीं तत्कृतेपि नाम गृहस्थस्य कृतेपि क्लेशः भवेत् अतः तदपि आलोकनीयम् अतः उभयदृष्ट्यापि वारं वारं भिक्षान्नम् एकस्मात् गृहात् न ग्राह्यम् एवं तर्हि कथं मधुकरवृत्तेः इव मुख्यत्वेन विधानात् नाम भिक्षा मधुकरवृत्तिवत् भवेत् यथा मधुकरं मधु पातुं प्रवृत्तं मधुपम् एकस्मात् सस्यात् अन्यत्र गच्छति एकस्मात् पुष्पात् यस्मात् पुष्पात् एकवारं मधु पूर्णरूपेण गृहीतं तत्र पुनः न गच्छति अन्यपुष्पमेव पश्यति तत् एवं तस्य पुष्पस्य ईषदपि आघातः यथा न भवेत् तथा स्वकीयपरागस्पर्शेण स्पष्टरूपेण तद्गत जिह्वां प्रसार्य तद्गतं मधु पिबति पुष्पस्य कृतेपि हानिर्न भवति एवञ्च भिक्षाग्रहणेन यस्मात् गृहात् भिक्षा गृह्यते तद्गृहस्य कृते हानिर्न भवेत् तथा भिक्षाकार्या ग्राह्या एतत् करोतु तत् करोतु इत्यादिरूपेण तत्कृते पूर्णरूपेण भारादिकं प्रदाय मया आगम्यते भिक्षायाः व्यवस्थां करोतु भिक्षायाम् एतद् भवितव्यम् एवं भवितव्यम् इत्यादिरूपेण कुत्रापि भारः न देयः येन तस्य स्वस्य साधुता एव अपगच्छति अतः तत्सर्वं व्रतभङ्गाय कल्पते अतः व्रतम् अन्यस्मै क्लेशावहं न भवेत् अपि तु क्लेशापहं भवेत् क्लेशस्य अपनयनं कुर्यात् क्लेशोत्पादनं न कुर्यात् अतः तत्तादृशमेव कर्तव्यम् इति कृत्वा मधुकरवृत्तेः इव मुख्यत्वेन विधानात् एकगृहे भोजनं स्व उदरपूर्त्यवध्यामान्नदानं वा आपत्कालविषयम् इत्यवसेयम् तर्हि कदाचित् एकगृहे एव भोजनं कर्तव्यं भवति खलु चेत् कर्तुं शक्नोति परन्तु आपत्काल
एकस्मिन्नेव गृहे आमान्न स्वीकारो वा एकस्मात् गृहादेव आमान्न स्वीकारो वा एकस्मात् गृहादेव भिक्षाग्रहणं वा कदाचित् आपत्कालः भवति चेत् दिनत्रयं दिनचतुष्टयं तत्रैव वस्तव्यम् आपतति वर्षधारा आयाति मुसलधारा आयाति तत्तादृशेषु सन्दर्भेषु कदाचित् अथवा कुत्रापि राइट्स् इत्युच्यते खलु तत्र कुत्रापि क्लेशादिकं चलति बहिर्गन्तुं न शक्यते तत्तादृशेषु अवसरेषु अथवा साधोः किमपि व्रतादिकं वर्तते चलितुं न शक्नोति तत्तादृशरूपेण एकत्रैव तदीयम् आराधनादिकं चलति यज्ञादिकं चलति सत्रादिकं चलति इत्येवं रूपेण भवति तत्तादृशेषु सन्दर्भेषु सः एकस्मात् गृहात् एव पक्वान्नम् आमान्नं वा स्वीकर्तुं शक्नोति परन्तु तत्कृते तद्गृहस्थस्य कृते तद्गृही कदापि क्लेशितः न भवेत् तथा अनेन मधुकरवृत्त्या एव भिक्षादिकं ग्राह्यम् इति स्पष्टरूपेण उपवारयन्ति आपत्कालविषयम् इदम् इत्यवसेयम् तथा च आह याज्ञवल्क्यः तत्र प्रमाणं दर्शयति ब्रह्मचर्ये स्थितो नैकस्यान्नमद्यादनापदी ब्रह्मचर्ये स्थितः अपि एकस्यैव अन्नं न अद्यात् अनापदि न अद्यात् आपदि अद्यात् इत्यर्थः आपत्काले स्वीकर्तुं शक्नोति एकस्य एकस्यान्नमनापन्नो भिक्षुर्भुञ्जीत न क्वचित् क्वचिदपि एकस्यैव अन्नम् अनापन्नः भिक्षुः न भुञ्जीत भिक्षुः अन्नं भोक्तुं शक्नोति परन्तु आपत्कालः नास्ति चेत् एकस्यैव अन्नं न भुञ्जीत इत्येवं रूपेण धर्मविवेके अपि स्पष्टरूपेण उपपादितत्वात् तादृशः अपि नियमः अनेन नैष्ठिकब्रह्मचारिणा ग्राह्यः इत्येतदर्थमेव स्पष्टयन्ति भाष्यकाराः ननु दिवानिद्रां परान्नञ्च पुनर्भुक्तिं व्रती त्यजेत् अंगिरस्मृतेः ब्रह्मचर्यव्रतवतोऽपि कथं भैक्षाचरणमुपदिश्यते इति चेन्न भैक्षस्य परान्नत्वाभावात् ब्रह्मचारी व्रती यो वर्तते दिवा निद्रां न कुर्यात् दिवा निद्रा त्यागः भवेत् त्यक्ता भवेत् परान्न पुनर्भुक्तिं परान्नभोजनमपि न कर्तव्यमित्यस्ति व्रती परान्नं त्यजेत् इति स्पष्टरूपेण अंगिरमहर्षेः वचनस्य विद्यमानत्वात् व्रतं तर्हि भिक्षान्नं करोति चेत् परान्नमभूत् खलु परान्नभोगः न कर्तव्यः इत्युच्यते परन्तु परान्नं भुङ्क्ते तस्य प्रश्नः इति कदाचित् सन्देहो भवेत् भिक्षा परान्नं न भिक्षा स्वान्नमिदम् एतत् कृते एव भगवता विनियम्य तद्गृहे आयोजितं यतोहि व्रते विद्यमानः स्वयं पाकं कर्तुं न शक्नोति भिक्षाचर्यां कृत्वैव स्वीकुर्यात् विधिरस्ति विध्यनुगुणरूपेणैव एषः गच्छति स्वीकरोति तदपि तत्कृते क्लेशो न भवेत् सप्तग्रहपर्यन्तं गच्छति तत्र उपलब्धं चेत् तत्कृते अन्यथा तत्कृते उपवासः अतः धाने धाने पे लिखा है खाने वालों का नाम इत्युच्यते खलु तद्वत् भिक्षाचर्यं यः करोति तदीय अन्नम् इत्येवं रूपेण तदन्ने लिखितम् अतः तदीयमेव तदन्नं परान्नं नास्ति परान्नम् इति कदा भवति एषः यदि तं क्लेशयित्वा भुङ्क्ते तदानीं परान्नं तदेव गृहस्थस्य कृते तत्परान्नं परन्तु ब्रह्मचारी एवञ्च भिक्षाचर्यां चरित्वा योऽयं भुङ्क्ते साधुः परिव्राट् तत्कृते तु इदं परान्नमेव न तत्र प्रमाणं दर्शयन्ति पश्यन्तु
भैक्षस्य परान्नत्वाभावात् तदाह अत्रिः अत्रिमहर्षिः एव तत्र दर्शयति सोमपानसमाभिक्षा भिक्षान्न प्रतिग्रहः सोमपानसमाभिक्षा सोमरसस्य पानं भवति खलु तत्समानमिदं भिक्षा नाम सोमरसेन यादृशम् अमृतपानतुल्यं भवति मृतिरहितो भवति मरणरहितो भवति तादृशं चैतन्यं प्राप्नोति अन्नान् तादृशेन भिक्षान्ने दोषो नास्ति भिक्षान्नं भगवते अनर्प्य यदि भुङ्क्ते तदानीं तत्र दोषः भिक्षान्नं भगवते समर्प्य अन्येभ्यः अपि अतिथिभ्यः प्रदाय भुङ्क्ते चेत् तत्र गुणातिशयः कीदृशः गुणातिशयः सोमरसस्य गुणातिशयः तत्र आयाति नाम अमृतप्रायं भवति इत्यर्थः भिक्षान्नम् अमृतप्रायं भिक्षान्नं गृह्यते अत एव खलु साधूनां करकमलात् किञ्चित् प्रसादरूपेण स्वीकुर्वन्ति किमर्थं भिक्षान्नं सोमपानतुल्यं नाम अमृततुल्यम् अमृतप्रायमिदं तस्य हस्तादायाति चेत् इतोपि अतिशयः अतः तादृशम् अन्नम् इदम् इति कृत्वैव तत् स्वीक्रियते इति कृत्वा विद्यमानत्वात् तत् परान्नं न सः प्रतिग्रहः एव न भवति प्रतिग्रहः इति चेत् दानं प्रतिग्रहः इत्यस्ति खलु दानं कर्तुं शक्यते एतत् स्वीकर्तव्यं खलु तस्य गृहात् सः प्रतिग्रहः एव न तत् तदीयदायित्वं यत्र दायित्वं तत्र प्रतिग्रहो न भवति कथमिति चेत् यज्ञे यागादिकं कृत्वा ब्राह्मणः दक्षिणां स्वीकरोति दक्षिणादानं नास्ति तत् दक्षिणायाः सः अधिकारी कुतः कृतं कर्म तदर्थं भृतिरूपेण तत् स्वीकरोति कर्तव्यस्य धनं तत् कर्तव्यधनं यदि सः न स्वीकरोति तर्हि कर्म नहि फलाय भवति अतः तत्तु भृतिरूपेण विद्यमानम् इदं भिक्षान्नं तदीयं दायित्वम् अतः सः स्वीकर्तुं शक्नोति सः प्रतिग्रहः न तेन एतदपि न मन्तव्यं मया साधोः कृते अथवा नैष्ठिकब्रह्मचारिणां कृते दानं कृतमिति तत्तु भवतां दायित्वं तद्दानं नास्ति दानं यत्र दरिद्रप्रभृतेभ्यः अन्नापेक्षिभ्यः यच्छति तद्दानम् एतस्य कृते अन्नापेक्षा अस्ति परन्तु अन्नाय तदन्नस्य कृते अयम् अधिकारी यदि सः अहं तदन्नस्य कृते अधिकारी इति स्वस्मै यावदपेक्षितं तदपेक्षया अधिकं स्वीकरोति तदानीं पुनः अनधिकारी सः दोषाय भवति अतः यावदपेक्षितं तदपि स्वकीयबुभुक्षानिवृत्त्यर्थं तावत् कृते तु सः अधिकारी एव किमर्थमिति चेत् सः भिक्षाम् अधिकां स्वीकृत्य परस्तात् दिनस्य कृते इति स्थापयितुमपि न शक्नोति स्थापयति चेत् दोषी पुनः अद्य लब्धम् अद्य भोक्तव्यं श्वः न लब्धं तर्हि श्वः न उपादेयं केवलं जलं पीत्वा स्वापः कार्यः तावन्नियन्त्रणं भवेत् मनसि विश्वासः भवेत् आत्मविश्वासः भवेत् धैर्यं भवेत् तदानीमेव नैष्ठिकं व्रतम् आचरितुं शक्नोति अन्यथा तु न अतः स्पष्टयन्ति यत्र पश्यन्तु सोमपानसमाभिक्षा भिक्षान्नं न प्रतिग्रहः परान्नं नैव भिक्षा स्यात् भिक्षा परान्नं न स्यात् न तस्याः परपाकता परमुद्दिश्य सः तत्र पाकः न कृतः एषः स्वकीय अधिकारानुगुणत्वेन रूपेण तत्र समागतः भवान् तु गृहस्थः कश्चित् सागतः चेत् भिक्षार्थं तस्मै त्वया तु देयं तदीयं कर्तव्यम् अतः सः स्वीकृतवान् यदि परमुद्दिश्यैव अहं पाकादिकं करोमि तदानीं तत्परान्नं भवति परमुद्दिश्य क्रियमाणं पाकं नास्ति खलु स्वस्मै
स्वामुद्दिश्यैव सः करोति तत्र गृहे अतः तत् परान्नं नास्ति भिक्षा माधुकरी नाम सर्वपापप्रणाशनी भिक्षा सर्वपापप्रणाशनी सा माधुकरी माधवकररूपेण वर्तते एक अर्थद्वयं मधुकरः सः कीटविशेषः तद्वृत्त्या तत् उपादत्ते अतः मधु यथा मधुरं तद्वत् भिक्षापि मधुरविशिष्टा एव मधुरा एव एवं मधु यथा अमृतप्रायं तथा इदमपि अमृतप्रायं भिक्षा अमृतप्रायम् अमृततुल्यं सोमपानतुल्यम् इति अत एव उक्तम् एवं मधुकरवृत्त्या अवाप्त भिक्षा सर्वेषां पापानां विनाशिका भवति पापविनाशकरी परान्नं तु पापविनाशकरं न भवति परान्नं तु परम् उद्दिश्य कृतम् अन्नादिकं पापाय भवति इदं तु पापाय न भवति भिक्षा यदि वयम् उत्सवादिनिमित्तं गच्छामः आह्वानम् उपादाय गृहे तत्र संस्कारादि उत्सवादिकं भवति नाम जातकर्म नामकरणम् अन्नप्राशनं विवाहः उपनयनम् इत्यादि रूपेण तदानीं निमन्त्रणम् अनुसृत्य गच्छामः तत्र अस्मान् उद्दिश्यैव तत्र पाकादिकं चलति तत् परान्नम् गृहे गृहस्थः अन्नं यत् करोति तत् भगवते एव करोति भगवदर्पणार्थं कश्चित् आयाति वा इति अतिथिनिरीक्षणेऽपि भवति अतिथिर्नायाति भिक्षुकरूपेण एषः साधुः नैष्ठिकः समायाति सः स्वाधिकारं तत् अन्नम् उपादातुम् अर्हति तत् परान्नं न सः स्वस्मै एव मनसि विधाय निर्मितमन्नं तस्मात् भागः गृह्यते अन्नं किं भवति चतुर्धा विभज्यते एकमन्नं स्वस्मै अपरमन्नं अतिथिसत्काराय अपरमन्नं भिक्षाचर्ये यो आयाति तस्मै अन्यदन्नं माधवस्य नाम साक्षात् परमपुरुषस्य तत् माधवकररूपेण विद्यमानं नाम ये परं माधवस्य परमपुरुषस्य भगवतः भक्ताः तत्तादृशानां कृते दीयमानं कररूपेण विद्यमानं तत् सेवकानां कृते दीयमानमिदम् अतः माधवकररूपेण विद्यमानमिदं भिक्षारूपेण प्राप्यमानं न हि कदापि पापाय भवति प्रत्युत सर्वपापप्रशमनाय कल्पते स्पष्टरूपेण वदति भिक्षा माधुकरी नाम सर्वपापप्रणाशनी तत्र मन्दिरादिषु कुत्रचित् विशिष्टरूपेण अस्माकं ग्रामे मन्दिरे यत्किमपि यत्र क्वापि यस्मिन् कस्मिन्नपि मन्दिरे भगवत्कृते अर्पणं भवति चेत् तत्र मधुकरभागः यो वर्तते सः रामानुजाचार्याणां कृते आयाति रामानुजाचार्यमन्दिरस्य सेवां वयं कुर्मः अतः वयमेव तद्भागं स्वीकुर्मः सर्वत्रापि गत्वा तन्मन्दिरे गत्वा अतः तन्मधुकरवृत्त्या साधुः रामानुजाचार्यः तत्कृते दीयमानं कररूपं तत्प्रसादरूपेण वर्तते भगवत्प्रसादरूपेण विद्यमानं तत् माधवकररूपेण विद्यमानं तत् अन्नं चतुर्धा विभज्य तत्र एकभागरूपेण विद्यमाने अंशतः प्राप्यमानं तत् देवस्य अंशरूपेण वर्तते अस्य अंशस्य अयं साधुः मधुकरवृत्त्या जीवमानः साधुः परमहंसः परिव्राजकः
तदीयः करविशेषः अयं तत्कृते दीयमानः अयं तत्कृते एव इत्येवं रूपेण वर्तते अतः तत्कृते दायित्वं नाम आचार्यस्य कृते परमहंसस्य कृते साधोः कृते अयं कररूपेण विद्यमानः तत्कृते इत्येवं रूपेणैव विद्यमानः सः अन्योद्देशेन न वर्तते तदुद्देशेनैव वर्तते अतः तत् परान्नं न भवति तत् भिक्षान्नम् इत्याकारकं यद्वर्तते माधवकररूपेण विद्यमानं तत् मधुपानसमं सोमपानसमं मधुपानसमं सोमपानसमं नाम अमृतपानसमम् अमृतप्रायम् अमृतप्रायत्वादेव हेतोः सर्वपापप्रशमनी सर्वेषां पापानां विनाशकरी अतः मधुकरवृत्त्या देव अंशरूपेण आगतः प्रसादः यो वर्तते सः अन्यप्रसादापेक्षयापि उत्कृष्टः भिक्षया प्राप्यमाणः प्रसादः भागवतभिक्षा साधुभिक्षा इत्येवं रूपेण वर्तते इत्यर्थः अतः भिक्षा माधुकरी नाम सर्वपापप्रणामशनी भिक्षाहारो निराहारः प्रोच्यते भिक्षुको नरः भिक्षाहारः इत्यायाति चेत् सः भिक्षया एव जीवमानः तद्विना अन्यत् किमपि नास्ति भिक्षाहारः निराहारसमः कथं निराहारसमः इति चेत् भिक्षायां कियद् आयाति अल्पमेव आयाति तावता एव सः तृप्तः भोगी चेत् एवं नास्ति विविधम् अन्यान्यं यदा कदापि पुनः पुनः अपि पाकादिकं कृत्वा अपि भोक्तुं शक्नोति अयं तु एकरीत्या सीमितः भवति अतः निराहारसमः भिक्षा निराहारसमः इति प्रोच्यते प्रकर्षेण उच्यते नाम अत्यन्तम् उत्कृष्टरूपेण भिक्षायाः विषये उपपादनादिकं शास्त्रेषु वर्तते इत्यर्थः अतः भिक्षा परान्नं न अतः परान्नभोजनं न कर्तव्यम् इत्येवं रूपेण नैष्ठिकस्य कृते अस्ति चेदपि भिक्षान्नं परान्नं न भवति तत्तु स्वान्नमेव नक्तात् परश्चोपवासः उपवासादयाजितम् अयाचितात् परं भैक्षं तस्मात् भैक्षेण वर्तयेत् नक्तात् परश्च उपवासः नक्तम् इति रात्रिः रात्रिः भवति चेत् पुनः सः भिक्षार्थं न गच्छति न गच्छति रात्रिसमये भिक्षा एव न कार्या भिक्षात् परश्च नक्तात् परश्च उपवासः रात्रिसमय अनन्तरं तु उपवास एव उपवासस्य विद्यमानत्व उपवासे अस्ति अतः याचनां न करोति अतः इदम् अयाचितं भिक्षया प्राप्यमाणं यदस्ति तत् याचितं न भवति तत् अयाचितं किमर्थम् अयाचितम् इति चेत् याञ्चां कृत्वा न प्राप्नोति सः स्वकीय दायित्वदृष्ट्या एव कर्तव्यदृष्ट्या एव गत्वा तत्र भिक्षां देहि इत्येवं रूपेण वदति तदानीं तेपि दायित्वमिति मत्वा एव आगत्य प्रसादादिकं यच्छन्ति तत्कृते एव यच्छन्ति अतः तत् भिक्षान्नम् इत्याकारकं याचितान्नं नास्ति अपि तु अयाचितान्नम् अयाचितान्नम् इति यदि भवति तदानीं याचनया प्राप्त अन्ये यो दोषः स दोषः अत्र न भवति अतः भिक्षा याचितान्नमेव न वयं सामान्यरूपेण सर्वत्रापि भिक्षया प्राप्यमिति चेत् तत् याचितान्नम् इत्येवं रूपेण चिन्तयामः दरिद्राः यथा याचनां कुर्वन्ति तत्समानयाचनां साधवः कुर्वन्ति इत्येवं रूपेण चिन्तयामः चेत् एतादृशः दोषः जागर्ति एतादृशः विचारः जागृतः भवति एषः विचारः कुविचारः
यत्र यस्य दायित्वं सः कर्तुं शक्नोति। ब्रह्मचारी भिक्षार्थं गच्छति चेत् तद् दायित्वं तस्य। यदधिकं तत्रापि भवतां प्रहारादिकं कृत्वा बलाद्वा भवत्परस्तात् सः न स्वीकरोति। याञ्चां कुर्वन् गच्छति, भवत्सविधे अधिकमस्ति चेत् एतस्य परिरक्षणं मम दायित्वम् इति भावः अस्ति चेत् भवता दीयते। देयम् इति मत्या तु न दीयते। दीयते चेत् तदानीं सः न स्वीकरोत्यपि, न स्वीकुर्यादपि। अतः बहवः उञ्छवृत्त्या ये परं कुर्वन्ति गच्छन्ति, ते कुत्रचित् स्वीकुर्वन्त्येव न अग्रे गच्छन्ति। तेषां मनसि साक्षात् स्वतः एव कश्चन भावः जागरितः भवति, एतस्मात् प्राप्यमाणं कदाचित् दुर्दानम् इति। दुर्दानम् इति गम्यते चेत्, अवगम्यते चेत् अलं ते अग्रे सरन्ति, मास्तु इति कृत्वा। अतः तादृशं सर्वमपि एकरीत्या वयं सामान्यभिक्षा दरिद्रभिक्षादिकं यद्भवति तत्समानरूपेण विचिन्त्य एतत् कदा कथयामः चेत् दोषो भवति। अतः याचितान्नम् अमृतप्रायं भवति, नाम भिक्षया प्राप्यमाणं भिक्षान्नम् अमृतप्रायं भवति। अयाचितात् परं भैक्ष्यं, याचनं कृत्वा स्वीक्रियते चेत् तत्र दोषः। याचनं न करोति, अयाचितम्, अयाचितादपि परं याचनामेव न करोति, आगत्य यच्छति चेत् तत् श्रेष्ठम्। इदानीं तदेव कुर्मः। किं सः न जानाति वा साधुः अस्मिन् आश्रमे अस्ति इति आगत्य देयं, तत् अयाचनं, याचनमेव न क्रियते, आगत्य यच्छति। तस्मादपि वरं भिक्षा। अहम् आश्रमे भवामि, धनिकाः आगत्य यच्छन्ति, ते तु ते स्वकीयं दायित्वमिति मत्वैव यच्छन्ति। मया तु याचनापि न कृता, तथापि आगतं, तत् अयाचितान्नं, तदपेक्षयापि श्रेष्ठं भिक्षान्नम्। अहं गत्वा मदीयदायित्वमिति मत्वा मत्कृते यावदपेक्षितं तावत् भिक्षया गृह्णामि चेत् तत् अयाचितान्नादपि श्रेष्ठम्। अयाचितात् परं भैक्षम्, अतः भैक्षेण वर्तयेत्। एकम् आश्रमं निर्माय तत्र अहं भवामि, तत्र आगत्य सर्वे यच्छन्तु इति वदामि चेत् तद् अयाचितान्नं, तदपेक्षया वरं भैक्षमन्नम् इति। अतः भैक्षान्नस्य कृते अमृतप्रायत्वं सर्वदोषप्रशमनत्वञ्च ऋषिभिः सम्यक् परामृश्य अवगत्य अनुभूय अस्मत्कृते उपदिष्टम्। अतः सदानन्दमुनयः तत्सर्वं प्रमाणादिकम् उद्धृत्य अस्मत्कृते उपपादयन्ति इति विश्वेश्वरपद्धतौ स्मृतिः। विश्वेश्वरपद्धतिग्रन्थे स्मृतिवाक्यस्य उद्धरणमपि कृतम्। एवं भिक्षान्नं श्रोत्रियान्नं च भूतशेषं च यद्धविः आनखाच्छोधयेत् पापं तुषाग्निरिव काञ्चनम्। कियद्वदन्ति पश्यन्तु। भिक्षान्नं श्रोत्रियान्नं, श्रोत्रियान्नम् इति चेत् श्रुतिम् अवलम्ब्य जीवमानः वैदिकः तद्गृहस्य अन्नं, ब्राह्मणस्य वैदिकब्राह्मणस्य गृहे उपलभ्यमानम् अन्नं श्रोत्रियान्नं। श्रुत्युक्तं कर्मादिकं करोति खलु, सन्ध्या उपासनादिकम्, एवञ्च अग्निहोत्रं, नित्याग्निहोत्रादिकं, नित्यनैमित्तिकादि काम्यकर्मादिकं सर्वम् अनुष्ठानं कुर्वन्नेव जीवति खलु। तादृशः श्रोत्रियः ब्राह्मणः, तद्गृहान्नं तस्मात् प्राप्यमानम्। एवं हुतशेषं, यज्ञे होमः क्रियते, अन्ते शेषरूपेण भवति खलु शिष्टम् अन्नं, हुतशेषम् अन्नं, तदपि सर्वपापप्रशामकं। तत् हविरन्नम् इत्येवं रूपेण उच्यते। हविः, हविष्यं, हविष्यान्नं, तत्सर्वं पूर्णरूपेण पापस्य विनाशं करोति।
कथम आनखात् नखशिखान्तं विद्यमानं पापं नाशयति परिपूर्णरूपेण किंचिदपि शिष्टं न भवति तथा पापस्य विनाशं करोति किं भिक्षान्नं तत्र भिक्षान्नमपि समाविष्टम् अयाचितान्नम् अस्ति तदपेक्षया भिक्षान्नं पूर्णरूपेण पापं नाशयति कथं इति चेत् तत्र दृष्टान्तं ददाति यथा तुषे विद्यमानः अग्निः स्वर्णस्य पूर्णरूपेण रसद्रवीभूतं करोति सोना है उसको गर्म करके द्रवीभूत करने के लिए वो क्या करता है सामान्य अग्नि का नहीं यूज करता है तुषाग्नि को करते हैं जिसमें अत्यंत उत्कृष्ट अग्नि का शाख उत्पन्न होता है माने पावर हीट तो यथा तुषाग्नि स्वर्णं द्रावयति तद्वत् नखशिखान्तं पापं सर्वमपि इदं भिक्षान्नं द्रावयति नाम विनाशयति एतावन् माहात्म्यं भिक्षान्नस्य कृते वर्तते अतः भिक्षान्नं कदापि परान्नं न भवति तत्तु स्वान्नमेव तत्कृते पापविनाशकरूपेण विद्यमानमन्नं भिक्षान्न जीवनं सर्वान्न जीवनापेक्षयापि अत्यन्तमुत्कृष्टम् कृत्वा तद्रीत्या जीवितुं कदाचित् वयं प्रयत्नं कुर्मः चेदेव तदीयं माहात्म्यम् अवगतं भवति अन्यथा तु न इदानीं धनसंग्रहार्थं वा अन्नसंग्रहार्थं वा किमपि ऐश्वर्यसंग्रहार्थं वा भिक्षा क्रियते चेत् तदानीं तद् भिक्षा न भवति केवलं शरीरधारणार्थं भिक्षा अन्य समयेषु पूर्णरूपेण भगवदनुसन्धाने तपसि च निरतः व्रते निश्चितः निरतः सद्विद्यायां निरतः सच्छास्त्र अध्ययने तद् उपपादने तत्र निरतः तादृशः स्वशरीर संरक्षणार्थम उपासना योग्यत्वेन रूपेण स्वशरीर संरक्षणार्थम यदा भिक्षां चरते तदानीमेव भिक्षान्नस्य पापप्रशमनत्वं कीदृशं वर्तते इति साक्षात्कर्तुं शक्नोति अनुभोक्तुं शक्नोति अन्यथा तु न अहिरेव अहेः पादान् विजानाति न संशयः साधुरेव साधुवृत्तेः वैभवम् अवगन्तुं शक्नोति नान्यः परिव्राजकः साधुः आचार्यः रामानुजः यति सार्वभौमः तादृशवृत्तौ विद्यमानः एव तदीयं वृत्तेः तदीयवृत्तेः माहात्म्यं गुणम् अवगन्तुं शक्नोति अन्यः न अतः भिक्षां चरित्वा पश्यामः चेत् भिक्षायाः माहात्म्यं स्पष्टम् अनुभूतं भवति अतः तत्कृते अपरं नाम उञ्छवृत्तिः उञ्छवृत्तिः प्रत्यहम् उञ्छवृत्त्या एव जीवनं ब्रह्मज्ञानी करोति तद् उञ्छवृत्त्या आगतं यद्वर्तते धान्यादिकम् अथवा भिक्षादिकं तद्वारा स्वगृहस्य पोषणमपि कर्तुं शक्नोति यदि सः उञ्छवृत्त्या जीवमानः व्रती गृहस्थः तदपि भवितुमर्हति परन्तु तत्कृते किञ्चिदिव नियमः अधिकः सः आनयेत् पाकादिकं कुर्यात् अतिथिपूजनादिकं कुर्यात् अनन्तरं तद्भिक्षान्नं नाम उञ्छवृत्त्या प्राप्तमन्नं स्वभोगाय उपयुञ्जेत् उभयत्रापि किञ्चिदिव भेदः अतः भिक्षान्नस्य माहात्म्यं स एव विजानाति अतः तत् स्पष्टयति तत् तुषाग्निरिव काञ्चनम् इति वसिष्ठस्मृते प्रोक्तमिदं वचनं
अपरमपि वदति व्यासस्मृतिवचनं नीलीपट्टे जलं तक्रे गोशालां म्लेच्छमन्दिरे भिक्षा माधुकरी चैव पवित्राणि युगे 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 पवित्राणि वस्त्रे नीलं भवति खलु नैल्यं गळि गळि तत् पवित्रं यद्यपि तत् नैल्यं नीलवर्णः यद्यपि अशान्तवर्णः नीलवर्णः शनैश्चरवर्णः खलु सः अशान्तवर्णः परन्तु वस्त्रे पवित्रकरी नीले नीली पट्टे नाम वस्त्रे जलं तक्र जलम् अपवित्रं परन्तु तक्रे मिश्रितं जलं पवित्रं पश्यन्तु वयं कदाचित् अन्यत्र गच्छामः यस्य कस्यापि गृहे जलं पातुं अस्मत्कृते अवकाशो नास्ति परन्तु तक्रं पातुम् अवकाशो अस्ति तक्रे मिश्रितं जलं पवित्रमेव यद्यपि जलं तत् जलं न तत् जलं न तक्रं परन्तु तक्रे मिश्रितं जलं तन्मिश्रणादेव तज्जले पावित्र्यम् आगतं नाम गवयस्पर्शात् कीदृशं पावित्र्यं तत्र समायाति पश्यन्तु गो सम्बन्धी गव्यस्य स्पर्शात् गव्यस्य तस्य क्षीरस्य स्पर्शात् क्षीरसम्बन्धी तक्रस्य स्पर्शात् एवं म्लेच्छमन्दिरे गोशाला अस्ति चेत् पवित्रं म्लेच्छमन्दिरमिति चेत् मुस्लिं जनानां मन्दिरं तत्र गोशाला अस्ति चेदपि गोशाला तु पवित्रं तत् म्लेच्छमन्दिरमपि पवित्रं भवति नाम तस्मात् गोशालायुतं म्लेच्छमन्दिरगत अथवा म्लेच्छमन्दिरगत गोशालातः क्षीरमपि उपादातुं शक्नोति तत् पवित्रमेव भवति यद्यपि म्लेच्छमन्दिरम् एवं मधुकरीवृत्त्या प्राप्ता भिक्षा अपि पवित्रा भिक्षा च माधुकरी एतत् सर्वं युगे युगे पवित्राणि एतद्युगे पवित्रं कृतयुगे पवित्रम् एतत्तु कलियुगः अत्र तु म्लेच्छमन्दिरे विद्यमाना गोशाला अपवित्रा इत्येवं रूपेण वक्तुं न शक्यते यद्यपि तत्र सः गोवधादिकमेव कृतवान् स्यात् परन्तु तत्र विद्यमाना गोशाला तु पवित्राय तस्मात् क्षीरादिकम् अवाप्तुं शक्नोति वैदिकः अपि इति व्यासस्मृतेश्च प्रत्यहं भिक्षाचरणमेव युक्तम् अतः व्यासस्मृतिरपि तत्र प्रमाणरूपेण विद्यमानत्वात् भिक्षाचरणं युक्तं भिक्षाचरणं कृत्वा यशः अवाप्तुं शक्नोति अन्नादिकम् इत्यर्थः अत एव तदनाचरणे प्रायश्चित्तमुक्तं यदि भिक्षाचर्या न करोति नैष्ठिकः तदानीं तेन प्रायश्चित्तं कर्तव्यम् प्रायश्चित्तमपि उक्तं मयूखादौ किमिति मन्वादिभिः अपि उक्तम् अकृत्वा भैशिक्षाचरणम् असमिध्य च पावकम् अनातुरः सप्तरात्रम् अवकीर्णव्रतं चरेत् भिक्षाचरणं न करोति चेत् एवञ्च पावकस्य समिदाधानं पावकः नाम अग्निः अग्नेः प्रतिदिनं समिदाधानं कुर्यात् समिधा होमादिकं कुर्यात् तन्न करोति चेत् अनातुरः यदि कदाचित् आपत्कालः अस्ति तदानीं न करोति चेत् चिन्ता नास्ति अनापत्कालः आपत्कालः नास्ति तथापि अग्न्याराधनं न करोति ब्रह्मचारी भिक्षाचर्यां न करोति ब्रह्मचारी नैष्ठिकः तर्हि दोषः सः अवकीर्णव्रतं कुर्यात् अवकीर्णव्रतं तत्रैवाह अंगिराः अनापदिचरेद्यस्तु सिद्धां भिक्षां गृहे वसन् दशरात्रं पिबेद्वज्रम् आपत्काले त्र्यहं द्विजः आपत्कालः नास्ति तथापि भिक्षाचर्यां परित्यजति गृहे एव वसन् भुङ्क्ते तर्हि दोषः तदानीं किं कर्तव्यं
चेत् दशरात्रं पिबेद् वज्रम् आपत्काले त्रयः द्विजः आपत्कालेऽपि तेन तु भिक्षाचर्या कार्या एव आपत्काले न कृतं खलु इति चेत् तदानीं दिनत्रये उपवासः कार्यः एवं दिनत्रयम् उपवासः कार्यः एवञ्च वज्रकृच्छ्रं कर्तव्यम् इत्येवं रूपेणापि वदति पिबेद् वज्रं वज्रकृच्छप्रायश्चित्तम् इति चेत् यवान्नं भोक्तव्यम् अन्यदन्नं न तद्यवान्नेपि शुद्ध्यर्थं गोमूत्रमिश्रणं कर्तव्यम् गोमूत्रमिश्रितयवान्नस्वीकारः एव वज्रकृच्छप्रायश्चित्तम् इत्युच्यते तद् कृच्छ्रान्नम् इत्युच्यते कृच्छ्रान्नं नाम यवान्नं यवान्ने गोमूत्रस्य मिश्रणं कृत्वा पीयते तदानीं वज्रसमः सः भवति तत् वज्रं यथा दोषस्य दूरं सुदूरं निस्सारयति तथा इदं गोमूत्रम् एतस्मिन् विद्यमानं वज्रसमं दोषमपि निस्सारयति अतः वज्रकृच्छप्रायश्चित्तं कर्तव्यं कियद्दिनं यदि अनापदि करोति दशरात्रं दशवारं दशदिनं यदि आपत्काले तदानीं त्रिरात्रं त्रिवारं त्रिदिनं त्रियः एवं रूपेण वज्रकृच्छप्रायश्चित्तं कर्तव्यम् इत्येवं रूपेण स्पष्टरूपेण उपपादयति भगवद्भास्करः भास्कराचार्यस्य ग्रन्थे वज्रकृच्छोक्तं गोमूत्र यावकाहारं यावकम् आहारं यवसम्बन्धी आहारः इत्यर्थः एवं रूपेण विद्यमानम् अन्नादिकं तेन भोक्तव्यम् इत्येवं रूपेण उपपादयति इत्यर्थः इति परान्नभक्षणे दोषः यद्यपि अस्ति परन्तु भिक्षा परान्ना न भवति अतः भिक्षाचर्यां कृत्वैव अनेन वर्णिना स्वीयं जीवनं निर्वहणीयं तत्र अपराधः अपि नास्ति तत्र उच्चावचनियमः अपि यथा ग्रन्थेषु स्मृतिग्रन्थेषु सर्वत्रापि उपपादितः तादृशः एव परिपालनीयः अतः भिक्षान्नसमये वर्णिना पूर्वोक्तरीत्या जाग्रतेन भाव्यं परिवेषणादिकं स्त्रियादिसम्बन्धादिना वर्तते चेत् तत्रापि भिक्षादिकमपि न ग्राह्यं भिक्षादिकं न गृहीतम् इत्यनेन तत्र दोषोऽपि नास्ति तत्र अन्यः मार्गः एव तेन अन्वेषणीयः परिवेषणकर्त्री स्याद्यत्र स्त्री विप्रवेश्मनि न गम्यं तत्र भिक्षार्थं गन्तव्यमितरत्र तु